मधुसूदनाय नमः, त्रिविक्रमाय नमः, वामनाय नमः, श्रीधराय नमः, ऋषिकेशाय नमः, पद्मनाभाय नमः, दामोदराय नमः, शङ्कर्षणाय नमः, वासुदेवाय नमः, प्रद्युम्नाय नमः, अनिरुद्धाय नमः, पुरुषोत्तमाय नमः, अधोक्षजाय नमः, नारसिंहाय नमः, अच्युताय नमः, जनार्दनाय नमः, उपेन्द्राय नमः, हरये नमः, श्रीकृष्णाय नमः, श्रीकृष्णपरब्रह्मणे नमो नमः। उत्तिष्ठन्ति రెండు అక్షరాలు ఆవిడకి అమ్మ వెనకాల నుంచి వేసుకోండి అలాగా। ఉత్తిష్టంత ఏతే భూమి వారకాః ఏతేషాం విరోధేన బ్రహ్మకర్మ సమారభే। ఓం భూః ఓం భవః ఓం సవాః ఓం ఆహః ఓం జనాః ఓం దవః ఓం సత్యం ఓం తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో జనః ప్రచోదయాత్। ఓం ఆభోజ్యోతిరసమృతం బ్రహ్మ భూర్భువస్సువరో। మమ అనుకోండి। యజమానస్య ఉపాత్తదురతక్షేద్వారా శ్రీ పరమేశ్వర ప్రీత్యర్థం శుభాభ్యాం శుభే శోభనే ముహూర్తే శ్రీ మహావిష్ణోరాజ్ఞేయ ప్రవర్తమానస్య అద్య బ్రహ్మణః ద్వితీయపరార్ధే శ్వేతవరః కల్పే వైవస్వత మన్వంతరే కలియుగే ప్రథమపాదే జంబోద్వీపే భరతవర్షే భరతఖండే దేవాలये दैव सन्निधौ अस्मिन् वर्तमान व्यावहारिक चान्द्रमानेन श्री क्रोधि नाम संवत्सरे दक्षिणायने ग्रीष्म ऋतौ आषाढमासे शुक्लपक्षे चतुर्दश्यां वासराः स्थिरवासरे शुभनक्षत्रे शुभयोगे शुभकरण एवं गुण विशेषण विशिष्टायां शुभधतो श्रीमान् श्रीमतः अम्म गोत्रं दण्डिपालगोत्राः वीरवरप्रसादो नामधेयाः मणिमेखल श्रीलेखा नाम धर्मपत्नी समेतस्य विशाखा नक्षत्रजातायाः तुलारासौ जातायाः सह कुटुम्बस्य सबान्धवस्य सपुत्रकस्य सपुत्रिकस्य योगक्षेम सर्वजभय आयुरारोग्य ऐश्वर्याप्त्यर्थं श्री परमेश्वर प्रीत्यर्थं श्री सत्येन्द्र महिमान् नामधेयोऽहं सकल विद्या पारंगता सिद्ध्यर्थं అంతేనండి। सकल विद्या पारंगता सिद्ध्यर्थं చెప్పండి। మమ క్షేమ స్థైర్య విజయ అభయ ఆయుః ఆరోగ్య ఐశ్వర్య అభివృద్ధ్యర్థం ధర్మార్థ కామమోక్ష చతుర్విధ ఫల పురుషార్థ సిద్ధ్యర్థం మమ ఇహ జన్మని జన్మాంతరేషు చ మమ బాల్య యౌవన కౌమార వార్ధకేషు జాగ్రతు సుషుప్తి అవస్థాసు పునః పునః అనేకదా జనిత్వ కేనచితు కేనచితు పుణ్య విశేషేణ ఇదానీం మానుష్య జన్మ ప్రాప్తవతః మమ జన్మరాశి అపేక్షయ నామరాశి అపేక్షయా చ నవానాం గ్రహాణాం ఆనుకూల్యత ఫల సిద్ధ్యర్థం ఏ ఏ గ్రహాః అరిష్ట స్థానేషు స్థితాః తేభ్యః సకాశాత్ అత్యంత శుభ ఏకాదశ స్థాన ఫల అవాప్త్యర్థం విశాఖా నక్షత్ర పూర్వక ఆదిత్యాది నవగ్రహ దేవత ఉద్దిశ్య విశాఖా నక్షత్ర పూర్వక ఆదిత్యాది నవగ్రహ దేవత ప్రీత్యర్థం దుర్గా గణపతి క్షేత్రపాలక అభయంకర మృత్యుంజయాను ఉద్దిశ్య ఉద్దిశ్య తేషాం ప్రీత్యర్థం ఇంద్రాది అష్టదిక్పాలకాను ఉద్దిశ్య తేషాం ప్రీత్యర్థం మహారుద్ర సహిత శతచండీ యాగాక్షే కర్మణి షష్ఠదివస ప్రాతకాల నమక ప్రశ్న చమకానువాక సద్యోజాత సద్యోజాత। विधानेन कैलासयंत्र प्रस्तारेण महालिंग परमशिव देवता अनुग्रह प्रसादेन भ्रमरांब मल्लिकार्जुन स्वामी देवता अनुग्रह प्रसादेन लक्ष्मी गणपति देवता उद्दिश्य लक्ष्मी गणपति देवता प्रीत्यर्थं यथाशक्ति लक्ष्मी गणपति हवनपूर्वक महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी चंडी परादेवता प्रीत्यर्थं चंडी हवन आख्ये कर्मणि महाविद्या परम हवन पारायण आख्ये कर्मणि षष्ठदिवस प्रातःकाल नियमित ग्रह हवनाक्षं कर्म करिष्ये राजद्वारे राजमुखे सर्वदा दिग्विजय सिद्ध्यर्थं उन्नत व्यापार व्यवहार रंगेषु शुभं परंपरा प्राप्त्यर्थं चित्रलेखन व्यापार वृद्धिद्वारा कोटिलाभ प्राप्त्यर्थं सर्वारिष्ट शांत्यर्थं भ्रमरांब मल्लिकार्जुन स्वामी देवता अनुग्रह प्रसादेन महारुद्र सहित शतचंडी अनुग्रह प्रसादेन नियमित अघोर लक्ष्मी गणपति पूर्वक अघोर पाशुपत पूर्वक रुद्र हवनाक्षं कर्म करिष्ये। అక్షంతలు ఎలాగమ్మా అమ్మ ఒకసారి ఆగండి. ఈ అక్షంతలు ఉదకం ఆ ప్లేట్లో వదిలిపెట్టండి. భూర్భువస్సువరోం చత్వారి శృంగ భూర్భువస్సురోం చత్వారి శృంగ త్రయోస్య పాదా ద్వే శీర్షే సప్తాస్సాగోశ్చ త్రిధా బుద్ధో వృషభోరోర్వితి మహో దేవో మర్త్యాగం ఆవివేశ సప్తాహస్తచతుశృంగ సప్తజిఫ త్రిపాతపసర్వదా సుకాసేన సుస్మితః స్వాహాంతరిక్షే పార్శ్వే బిభ్రరక్నే వృతపాత్రం నిధారయన్న మేషారూఢం యథాబద్ధం గౌరవన్నమహాజసం ధూమధ్వజ్వల్లోహితాచ్యం సత్తాత్మసుఖామధం ఆత్మాభిముఖమాసేనమేవం ధ్యాయేతదాసనం ఏష హి దేవః ప్రతిశోను సర్వాः పూర్వో హి జాతస్య విగర్భేందః స్వవిజాయమానస్య జనిష్యమానः ప్రత్యంగుఖాత్తిష్ఠతి విశ్వతోముఖः ప్రాంగ్ముఖాగ్నే విసంజార్లో ప్రాంగ్ముఖాగ్నే మమ అభిముఖో భవ సుముఖో భవ సుప్రసన్నో భవ వరదో భవ యథోక్త జిహ్వయాకులహన ఓం భూర్భువస్సవాహ తత్సవితృవరేణ్యం భర్గో దేవస్య ధీమహి ధియో నః ప్రచోదయాత్ స్వగణపానన ప్రదక్షిణమగ్నిమోక్ష అలంకృత్య ఓం అగ్నయే నమః హుతవాహాయ నమః హుతాసనే నమః కృష్ణవత్మనే నమః దేవముఖాయ నమః సప్తజిహ్వాయ నమః వైశ్వానరాయ నమః జాతవేదసే నమః అనుమతేన మన్యస్వ సరస్వతేన మన్యస్వ దేవసవితః ప్రసూవా దేవసవితః ప్రసూవా. ఓం గణపతయే నమః. ప్రణవమాకారమై ప్రణవమే ప్రాణమై ప్రణవాత్మకుండైన ప్రణవ గణపతికి ప్రమథనాధునికి పర్వతరాజనందినికి ప్రథమ పుత్రుకుడైన ప్రథమ గణపతికి ప్రణత దిక్పాలక ప్రణిపత్తి ప్రస్తుతి ప్రహ్లాదముఖుడైన ప్రణుత గణపతికి ప్రసవర్ప సర్పణ ప్రళయకాలాతీత ప్రతిభా విభాసిత ప్రకృత గణపతికి. ప్రణవపూర్వక మంత్ర పురస్సరముగా ప్రప్రథమ పూజ గావించి ప్రస్తుతించి ప్రకట భక్తి ప్రపత్తి ప్రదక్షిణించి ప్రణుతి చేసెదనాదు ప్రధానగతికి. నిఖిల నిగమాగమానీక శాస్త్ర సమస్త సారైకధునికి శ్రీ విఘ్ననాథునికి సర్వగ్రహానేక తారా భువన భవన విశ్వస్తపతికి శ్రీ విఘ్న గణపతికి అఖిల లోకేశ సంస్థవనీయ గరిమ మహానుభావునికి శ్రీ విఘ్నదేవునికి సర్వకార్యారంభ సత్కార సంగ్రహి తాగ్రేశరునికి శ్రీ విఘ్నేశ్వరునికి హృదయ సదన కవాటము తెరచి నిలిచి పలుకుచుంటి శుభోదయ స్వాగతము పద సరోజములన్మది పాదుకొల్పి చేసుకుందును భావ నివేదనము. శైలాక్ష శిఖరాగ్ర కైలాసమేలు ముక్కంటి నిన్ కన్నార కన్న తల్లి కార్ముక కృత కరత్ కళ్యాణ కులశీలు కాంత నిన్ కైలార కన్న తండ్రి అభ్రంచరారాధ్య శుభ్రాంబువై వెల్గు సున్న గంగమ్మని పిన్న తల్లి పయసార్ణవతరంగ ఫణిరాజశయనుండు శ్రీనివాసుండు నీ మేనమామ దేవతానీకిదే మహాధ్యక్షుడైన కార్తికేయుడు నీకు సహోదరుండు స్వామిని విభవమునకేమి కొరత విఘ్ననాయక విశ్రుత విమల చరిత సుధగౌరి కలశాబ్ధి మదించుటకు ముందే బుధులు నీకిడత ప్రప్రథమ పూజ ప్రళయ కాలావీల భడబానల జ్వాల హాలాహలోత్కీల జాలిధూళి జగదంబ కనుసన్న జగదీసుదయ వల్ల విభదప్తి గడచి నింతలచి కొలిచి మరల పారావార మదన యజ్ఞంబులో సుధతోడ బహుళ సంపదల సిరులా పొంది తుష్టిని పుష్టిని చెందినటులా కాకనెప్పుడు ముందుగా నీకు పూజ చేసి ఏ పనినైనను చేయునటులా దిద్దుమయ్య పరాంబిక ముద్దులయ్యా. వేదండముఖ ఇచ్చుకోదండ నిరతమ్ము నీ అండదండ మాకుండ నిమ్ము సారంగవదన మనసారంగ నింగొల్వ చేరంగ చను అంతరంగమిమ్ము మాతంగ వక్త్రయిక మీ తండ్రి తల్లులే మా తండ్రి తల్లిగా మసల నిమ్ము దంతావలాశ్య నీ దంత శితకాంతిలో చింతామణి ప్రభల్మెంచ నిమ్ము సామజానన నీ కరుణార సామరాపగా సలిలంబుల నీ పదాల మ్రోల నిశ్చల భక్తి మ్రోకరించి వ్రాలి మ్రొక్కిడి మమ్ముల గ్రోలనిమ్ము. ఆ ओम गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमो। స్వాహ అన్నప్పుడల్లా ఒకటి వేస్తున్నాడమ్మా. ఓం గణానాం త్వా గణపతిం హవామహే కవిం కవీనాముపమశ్రవస్తమో. ఓం ఆయన నెయ్యి మీరు సైమల్టేనియస్గా వేస్తారు. ఓం గణానాం త్వా గణపతిం హవామహే కవిం కవీనాముపమశ్రవస్తమో. ఓం గణానాం త్వా గణపతిం హవామహే కవిం కవీనాముపమశ్రవస్తమో. ఓం గణానాం త్వా గణపతిం హవామహే కవిం కవీనాముపమశ్రవస్తమో. ओम गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तवम्। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय समानय स्वाहा स्वाहा। श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। श्रीं ह्रीं क्लीं ग्लौं। आरंभादि आशांत पर्यंत मध्ये श्री लक्ष्मी गणपति मूलमंत्र सहित श्री गणपति गायत्री महामंत्र हवनेन भगवान सर्वात्मकः सर्वं श्री यज्ञेश्वरार्पणमस्तु। यज्ञेश्वर सुप्रीणातु। ఇప్పుడు అందరూ కూడా మహాలక్ష్మ్యాయ ఇదం నమమ, మహాలక్ష్మ్యాయ ఇదం నమమ అనుకుంటూ మహాలక్ష్మి అమ్మవారిని ధ్యానం చేసుకుంటూ వేస్తూ ఉండాలి. మేడం మీరు ఆ పళ్ళెం పక్కన పెట్టుకోండి. ఇప్పుడు మీకు ఏ ఏ దేవత హోమం చేసేటప్పుడల్లా ఆ దేవతకు సంబంధించిన సంకల్పం చెప్తూ ఉంటాను నేను. చెప్తాను చెప్తాను చెప్తాను. ఒక్కొక్క పుష్పం వేస్తున్నాను, ఒక్కొక్క పుష్పం వేస్తున్నాను. తదంగ పూర్వ సంకల్ప విధానేన పూర్వోక్త ఏవం గుణ విశేషణ విశిష్టాగామస్యాం శుభతిథౌ శ్రీ పరమేశ్వర ముద్దిశ్య శ్రీ పరమేశ్వర ప్రీత్యర్థం యజమానస్య మనః సంకల్పిత కార్య దిగ్విజయ సాఫల్యతా ఫలసిద్ధ్యర్థం సకల ఆర్థిక బాధ నివృత్తి ద్వారా శీఘ్రాది అతిశీఘ్రమేవ యజమానస్య రాజముఖే రాజద్వారే అఖండ లక్ష్మీ కటాక్ష ఫలసిద్ధి ద్వారా యజమానస్య గృహే ధన కనక వస్తువాహన ధేనుకాంచన పుత్ర పౌత్రాభివృద్ధ్యర్థం యథాశక్తి మహాలక్ష్మీ మూలమంత్ర హవనం కరిష్యే. ఓం అలాగే చెప్దాం. ఓం శ్రీం హ్రీం శ్రీం కమలే కమలాలయే ప్రసీద ప్రసీద శ్రీం హ్రీం శ్రీం మహాలక్ష్మ్యై నమః స్వాహా. ఓం శ్రీం హ్రీం శ్రీం కమలే కమలాలయే ప్రసీద ప్రసీద శ్రీం హ్రీం శ్రీం మహాలక్ష్మ్యై నమః స్వాహా. ఓం శ్రీం హ్రీం శ్రీం కమలే కమలాలయే ప్రసీద ప్రసీద శ్రీం హ్రీం శ్రీం మహాలక్ష్మ్యై నమః స్వాహా. శ్రీం హ్రీం శ్రీం కమలే కమలాలయే ప్రసీద ప్రసీద శ్రీం హ్రీం శ్రీం మహాలక్ష్మ్యై నమః స్వాహా. ఓం శ్రీం హ్రీం శ్రీం కమలే కమలాలయే ప్రసీద ప్రసీద శ్రీం హ్రీం శ్రీం మహాలక్ష్మ్యై నమః స్వాహా. శ్రీం హ్రీం శ్రీం కమలే కమలాలయే ప్రసీద ప్రసీద శ్రీం హ్రీం శ్రీం మహాలక్ష్మ్యై నమః స్వాహా. ఓం శ్రీం హ్రీం శ్రీం కమలే కమలాలయే ప్రసీద ప్రసీద శ్రీం హ్రీం శ్రీం మహాలక్ష్మ్యై నమః స్వాహా. శ్రీం హ్రీం శ్రీం కమలే కమలాలయే ప్రసీద ప్రసీద శ్రీం హ్రీం శ్రీం మహాలక్ష్మ్యై నమః స్వాహా. ఓం శ్రీం హ్రీం శ్రీం కమలే కమలాలయే ప్రసీద ప్రసీద శ్రీం హ్రీం శ్రీం మహాలక్ష్మ్యై నమః స్వాహా. శ్రీం హ్రీం శ్రీం కమలే కమలాలయే ప్రసీద ప్రసీద శ్రీం హ్రీం శ్రీం మహాలక్ష్మ్యై నమః స్వాహా. ఓం శ్రీం హ్రీం శ్రీం కమలే కమలాలయే ప్రసీద ప్రసీద శ్రీం హ్రీం శ్రీం మహాలక్ష్మ్యై నమః స్వాహా. శ్రీం హ్రీం శ్రీం కమలే కమలాలయే ప్రసీద ప్రసీద శ్రీం హ్రీం శ్రీం మహాలక్ష్మ్యై నమః స్వాహా. ఓం శ్రీం హ్రీం శ్రీం కమలే కమలాలయే ప్రసీద ప్రసీద శ్రీం హ్రీం శ్రీం మహాలక్ష్మ్యై నమః స్వాహా. శ్రీం హ్రీం శ్రీం కమలే కమలాలయే ప్రసీద ప్రసీద శ్రీం హ్రీం శ్రీం మహాలక్ష్మ్యై నమః స్వాహా. ఓం శ్రీం హ్రీం శ్రీం కమలే కమలాలయే ప్రసీద ప్రసీద శ్రీం హ్రీం శ్రీం మహాలక్ష్మ్యై నమః స్వాహా. ఓం శ్రీం హ్రీం శ్రీం కమలే కమలాలయే ప్రసీద ప్రసీద శ్రీం హ్రీం శ్రీం మహాలక్ష్మ్యై నమః స్వాహా. ఓం శ్రీం హ్రీం శ్రీం కమలే కమలాలయే ప్రసీద ప్రసీద శ్రీం హ్రీం శ్రీం మహాలక్ష్మ్యై నమః స్వాహా. శ్రీం హ్రీం శ్రీం కమలే కమలాలయే ప్రసీద ప్రసీద శ్రీం హ్రీం శ్రీం మహాలక్ష్మ్యై నమః స్వాహా. ఓం శ్రీం హ్రీం శ్రీం కమలే కమలాలయే ప్రసీద ప్రసీద శ్రీం హ్రీం శ్రీం మహాలక్ష్మ్యై నమః స్వాహా. శ్రీం హ్రీం శ్రీం కమలే కమలాలయే ప్రసీద ప్రసీద శ్రీం హ్రీం శ్రీం మహాలక్ష్మ్యై నమః స్వాహా. ఓం శ్రీం హ్రీం శ్రీం కమలే కమలాలయే ప్రసీద ప్రసీద శ్రీం హ్రీం శ్రీం మహాలక్ష్మ్యై నమః స్వాహా. శ్రీం హ్రీం శ్రీం కమలే కమలాలయే ప్రసీద ప్రసీద శ్రీం హ్రీం శ్రీం మహాలక్ష్మ్యై నమః స్వాహా. ఓం శ్రీం హ్రీం శ్రీం కమలే కమలాలయే ప్రసీద ప్రసీద శ్రీం హ్రీం శ్రీం మహాలక్ష్మ్యై నమః స్వాహా. ఓం శ్రీం హ్రీం శ్రీం కమలే కమలాలయే ప్రసీద ప్రసీద శ్రీం హ్రీం శ్రీం మహాలక్ష్మ్యై నమః స్వాహా. ఓం శ్రీం హ్రీం శ్రీం కమలే కమలాలయే ప్రసీద ప్రసీద శ్రీం హ్రీం శ్రీం మహాలక్ష్మ్యై నమః స్వాహా. శ్రీం హ్రీం శ్రీం కమలే కమలాలయే ప్రసీద ప్రసీద శ్రీం హ్రీం శ్రీం మహాలక్ష్మ్యై నమః స్వాహా. ఓం శ్రీం హ్రీం శ్రీం కమలే కమలాలయే ప్రసీద ప్రసీద శ్రీం హ్రీం శ్రీం మహాలక్ష్మ్యై నమః స్వాహా. శ్రీం హ్రీం శ్రీం కమలే కమలాలయే ప్రసీద प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः स्वाहा। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः स्वाहा। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः स्वाहा। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः स्वाहा। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः स्वाहा। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः स्वाहा। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः स्वाहा। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः स्वाहा। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः स्वाहा। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः स्वाहा। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः स्वाहा। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः स्वाहा। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः स्वाहा। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः स्वाहा। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः स्वाहा। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः स्वाहा। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः स्वाहा। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः स्वाहा। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः स्वाहा। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः स्वाहा। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः स्वाहा। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः स्वाहा। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः स्वाहा। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः स्वाहा। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः स्वाहा। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः स्वाहा। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः स्वाहा। हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां तां आवह जातवेदो लक्ष्मीमनपगामिनीं अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं चन्द्रां प्रभासां ससा ज्वलन्तीं श्रियं लोके देवदुष्टामुदारां आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः उपैतु मां देवसखः कीर्तिश्च मणिना सह। कीर्तिवृद्धिं ददातु मे स्वाहा। क्षुत्पिपासां मलान् ज्येष्ठामलक्ष्मीर्नाशयाम्यहो भूतिमसमृद्धिं च सर्वान् निर्णद मे गृहात् स्वाहा। गन्धद्वारान्तराधर्षां नित्यपुष्टाङ्गरीषिणी।